वीरः हनूमान् रावणस्य मरणम्। रामः रथे स्थित्वा यदा रावणम् उद्दिश्य बाणान् प्रयोक्तुम् उद्युक्तः तदा रावणस्य कोपः नितरां प्रवृद्धः। सः रामम् उद्दिश्य गन्धर्वास्त्रस्य प्रयोगं कृतवान्। रावणेन प्रयुक्तं तत् अस्त्रं झटिति अभिजानन् रामः प्रत्यस्त्रेण तत् निष्फलं कृतवान्। तदा रावणः दैवास्त्रस्य प्रयोगं कृतवान्। रामः तदपि अस्त्रं नाशितवान्। अनन्तरं रावणः रामम् उद्दिश्य राक्षसास्त्रस्य प्रयोगं कृतवान्। तस्मात् अस्त्रात् निर्गताः अनेके घोराः विषसर्पाः मुखेन अग्निं वमन्तः रामसमीपम् आगतवन्तः। तदा रामः अविलम्बेन गरुडास्त्रस्य प्रयोगं कृतवान्। तस्मात् अस्त्रात् उद्भूतः गरुडः विषमयान् तान् सर्वान् सर्पान् क्षणमात्रेण निगीर्णवान्। एतस्य सर्वस्य दर्शनतः रावणस्य कोपः पराकाष्ठां गतः। सः रामस्य उपरि विविधबाणानां वर्षणम् एव कृतवान्। शक्तिशालिना केनचित् बाणेन सः रामस्य रथस्य ध्वजस्तम्भम् अधः पातितवान्। पुनः कैश्चित् अस्त्रैः सः रथस्य अश्वान् व्रणितान् कृतवान्। आकाशे स्थित्वा रामरावणयोः घोरं युद्धं देवाः, गन्धर्वाः, यक्षाः, किन्नराः, किंपुरुषाः, चारणाः इत्यादयः पश्यन्तः आसन्। ते देवेन्द्रेण दत्तस्य रथस्य ध्वजस्तम्भस्य नाशं बाणानां प्रहारतः व्रणितं रामं च दृष्ट्वा नितरां खिन्नाः जाताः। युद्धे रावणस्य सामर्थ्यम् अधिकं दृश्यमानम् अस्ति इति ज्ञात्वा विभीषणः सर्वे वानराः च चिन्ताक्रान्ताः अभवन्। रावणः चिन्तितवान् यत् रामस्य संहारार्थम् एषः एव सुसमयः इति। अतः सः वज्रायुधतुल्यं शूलं हस्तेन गृहीतवान्। तच्च अस्त्रं कृष्णधूममेघं जनयत्। रक्तनीलज्वालायुक्तं सत् अपायकरं दृश्यते स्म। रावणः तत् शूलम् उन्नीय रामम् उद्दिश्य उक्तवान्, आये राम, एतत् शूलं भवतः अन्तं करिष्यति। क्षणाभ्यन्तरे एव न केवलं भवन्तं, भवदनुजं लक्ष्मणम् अपि एतत् संहरिष्यति। भवता मम अपमाननं कृतं यत्, मम पुत्राणां वधः कृतः यत्, राक्षसवीराणां संहारः कृतः यत्, तस्य सर्वस्य प्रतीकारं करिष्यामि अहम्। इदानीं पश्यामि भवन्तं कः रक्षयिष्यति इति। अनन्तरक्षणे एव तेन शूलास्त्रप्रयोगः कृतः अपि। तच्च शूलास्त्रं सर्वत्र ज्वालाः प्रसारयत्, धूममेघं सृजत्, सर्वत्र अन्धकारं प्रसारयत्, रामम् उद्दिश्य अगच्छत्। रामः तस्य निवारणार्थं यानि अस्त्राणि प्रयुक्तवान् तानि सर्वाणि दग्धानि जातानि। अस्त्रदाहात् उत्पन्नं भस्मं दृष्ट्वा एव रामः ज्ञातवान् यत् रावणेन प्रयुक्तम् एतत् अस्त्रं कियत् घोरम् इति। इन्द्रेण रथेन सह प्रेषितं महाशक्तिशाली एकम् अस्त्रं झटिति प्रयुक्तवान् सः। तच्च अस्त्रं रावणस्य अस्त्रेण घट्टितम् अभवत्। रावणस्य अस्त्रं शक्तिहीनं जातं सत् अधः आपतत्। एतेन रामस्य उत्साहः द्विगुणितं प्रवृद्धः। सः रावणम् उद्दिश्य विविधानि अस्त्राणि प्रयुक्तवान्। महाशक्तिशाली अस्त्रं व्यर्थं जातम् इति ज्ञातवतः रावणस्य मुखं तेजोरहितं जातम्। तस्य मनसि भीतिः उत्पन्ना, शरीरं कम्पमानं जातम्। रामेण प्रयुक्तेभ्यः बाणेभ्यः आत्मनः रक्षणं कर्तुम् अपि असमर्थः आसीत् सः। रावणस्य सारथिः एतं विषयं ज्ञातवान्।
अतः सः रथं रणरङ्गात् दूरं नीतवान्। रावणं सैन्यमध्ये अपश्यन्तः राक्षसाः हाहाकारं कृतवन्तः। यदा रथः युद्धभूमितः किञ्चित् दूरं गतः तदा रावणेन वस्तुस्थितिः ज्ञाता। सः सारथिविषये कुपितः सन् सारथिं तर्जितवान्। अये दुष्ट, ऋते मम आज्ञायाः किमर्थं भवान् रथं युद्धभूमितः दूरम् आनीतवान्? किं भवान् मां भीरुम् असमर्थं च मन्यते? किम् अहं शक्तियुक्तिप्रयोगं न जानामि? किम् अहं महावीरः न? मम अपमानस्य कारणीभूतम् एतत् कार्यं किमर्थं कृतवान् भवान्? एतदर्थं भवान् शत्रुपक्षतः कीदृशं प्रतिफलं प्राप्तवान्? धिक् भवन्तं, धिक् स्वपक्षघातकं, परया रथं रणरङ्गं नयतु रे अलम् अविवेकेन इति। एतत् श्रुतवतः सारथेः मुखं कान्तिहीनं जातम्। सः रावणम् उक्तवान्, प्रभो, अहं भवतः हितेच्छः अस्मि। अतः एव रणरङ्गतः रथं दूरम् आनीतवान्। तीव्रयुद्धे रतस्य रामस्य सम्मुखीकरणे तात्कालिकं भवतः असामर्थ्यं दृष्टं मया। भवान् श्रान्तः इव लक्षितः मया। तावदेव न, रथस्य अश्वाः अपि श्रान्ताः सन्ति। ते अवश्यं विश्रान्तिम् अपेक्षन्ते। अतः अहम् एतत् कार्यं कृतवान्। भवते अपि किञ्चित् विश्रान्तिः आवश्यकी इति चिन्तयामि अहम्। भवतः हितार्थम् एव एवं कृतं मया। अन्यः दुष्टविचारः कोऽपि नास्ति मम मनसि। युद्धभूमौ रथः कथं चालनीयः इत्यपि यदि अहं न जानीयाम् तर्हि अहं सारथिः कथं वा स्याम्? अस्तु तावत्, गतं तु गतम् एव। इदानीं किं करणीयम् इति आज्ञापयतु तावत् इति। सारथेः वचनं श्रुत्वा रावणः तदीयां राजभक्तिं समयस्फूर्तिं च मनसा एव श्लाघमानः हस्तात् अमूल्यं रत्नकङ्कणम् अपनीय तस्मै यच्छन् उक्तवान्, भवतः राजभक्त्या तुष्टः अहम् एतत् ददामि। रामः एकेन एव बाणप्रहारेण संहरणीयः इति मम अपेक्षा। मम श्रान्त्यादिकम् अचिन्तयन् भवान् एकाग्रचित्ततया रथम् अग्रे चालयतु। रामसमीपं रथं नयतु प्रथमम् इति। तदा रावणस्य सारथिः रथं चोदयन् रामस्य पुरतः रावणं नीतवान्। एतस्मिन् समये रामः अपि नितरां श्रान्तः आसीत्। रावणस्य सम्मुखीकरणार्थं तदीयं मनः इदानीं सिद्धः न आसीत्। राम-रावणयोः युद्धं द्रष्टुम् आगतेषु अगस्त्यः अपि अन्यतमः आसीत्। त्रिकालज्ञः सः रामम् उक्तवान्, वत्स राम, भवतः श्रान्तेः अपनयनार्थं नवोत्साहस्य प्राप्त्यर्थं च अहं भवन्तम् आदित्यस्तोत्रम् उपदिशामि। सर्वस्तोत्रेषु एतत् स्तोत्रम् उत्कृष्टम् अस्ति। एतस्य पठनतः भवान् अमितम् उत्साहं प्राप्स्यति। रावणं लीलया सम्मुखीकर्तुं शक्ष्यति च इति। एतावत् उक्त्वा सः रामम् आदित्यहृदयं नाम स्तोत्रम् उपदिश्य ततः निर्गतवान्। रामः तत् स्तोत्रं भक्त्या त्रिवारं जपितवान्। तेन तदीयः उत्साहः शक्तिः च द्विगुणितं प्रवृद्धे। सः धनुर्बाणादिकं गृहीत्वा महता उत्साहेन रावणस्य सम्मुखीकरणार्थम् इन्द्रेण दत्तस्य रथस्य समीपं गतवान्। सारथिं मातलिम् उक्तवान् रामः, रावणस्य संहारः करणीयः एव इति निश्चित्य इदानीं युद्धार्थं प्रस्थितवान् अस्मि। देवेन्द्रस्य सारथिः भवान् रथचालने सुनिपुणः। अतः रथचालनविषये मया सूचनीयं किमपि नास्ति। तथापि युद्धरतस्य मम कर्तव्यं स्मरन् वदामि, विना लोपं रथं चालयतु इति।
इति। एतद्विषये निश्चिन्तः भवतु भवान् इति मन्दहासपूर्वकम् उक्तवान् मातलिः। यदा रामः रथे उपविष्टवान् तदा मातलिः अश्वान् चोदितवान्। अश्वाः वेगेन वायुम् अनुकृतवन्तः। रथः अग्रे गतः। रणरङ्गे धूममेघः उत्पन्नः। स च धूलिराशिः रावणरथम् आवृत्य अतिष्ठत्। एतत् मातलेः रथचालनकौशलतः सिद्धम् आसीत्। एतत् दृष्ट्वा नितरां क्रुद्धः रावणः रामं लक्ष्यीकृत्य बाणवर्षणम् एव कृतवान्। रामः इन्द्रेण दत्तं धनुः उन्नीय तस्मिन् बाणान् योजयित्वा युद्धं कृतवान्। रामस्य युद्धव्यवहारे महान् उत्साहः स्फुटं दृश्यते स्म। अल्पेन एव कालेन राम रावणयोः युद्धं घोरस्वरूपं प्राप्नोत्। उभयपक्षीयाः अपि परस्परयुद्धं विस्मृत्य एतयोः युद्धं महता आश्चर्येण पश्यन्तः स्थितवन्तः। तेषां मुखे भयं प्रसृतम् आसीत्। रामरावणयोः युद्धस्य दर्शनात् भासते स्म यत् उभौ अपि एतत् युद्धं निर्णायकं भावितवन्तौ स्तः इति। एवं तयोः युद्धं किञ्चित् कालं प्रवृत्तम्। अत्रान्तरे रामस्य एकः तीक्ष्णः बाणः रावणस्य शिरः अकर्तयत्। किन्तु आश्चर्यं नाम क्षणाभ्यन्तरे एव रावणस्य शरीरे अपरं शिरः उत्पन्नं दृश्यते स्म। रामः अपरेण बाणेन तत् अपि शिरः कर्तितवान्। यावत् कर्तितं शिरः भूमौ अपतत् तावता अन्यः शिरः कण्ठभागस्य उपरि उत्पन्नम् आसीत्। एवं रामः शतवारं रावणस्य शिरः कर्तितवान्। तावद्वारम् अपि तत्र नूतनं शिरः उत्पन्नम् आसीत्। एतत् दृष्टवतः रामस्य अत्याश्चर्यम्। पूर्वं दण्डकारण्ये विराधस्य क्रौञ्चारण्ये कबन्धस्य च वधार्थं ये बाणाः उपयुक्ताः आसन् ते अपि इदानीं व्यर्थाः जाताः आसन्। एवं किमर्थं जातम् इति न ज्ञातवान् रामः। रामः रावणः च 7 दिनानि यावत् निद्रा विश्रान्त्यादिकम् अपि परित्यज्य अहोरात्रं युद्धं कृतवन्तौ। रावणस्य अन्तिमकालः सन्निहितः न आसीत् इत्यतः रावणं लक्ष्यीकृत्य प्रयुक्ताः रामबाणाः व्यर्थाः भवन्ति स्म। एतं विषयम् इन्द्रसारथिः मातलिः जानाति स्म। अष्टमे दिने यदा रावणस्य अन्तिमक्षणः सन्निहितः तदा मातलिः रामम् उक्तवान्, राम, योग्यः क्षणः सन्निहितः अस्ति, अतः अविलम्बेन ब्रह्मास्त्रं प्रयुज्य दुष्टस्य रावणस्य वधं करोतु इति। मातलेः वचनस्य अनुगुणं सर्पाकारकं भयजनकम् अस्त्रं गृहीतवान् रामः। तदेव ब्रह्मास्त्रं नाम। तच्च अस्त्रं महाप्रकाशेन विराजते स्म। पूर्वं ब्रह्मा इन्द्रस्य निमित्तम् एतत् अस्त्रं सृष्टवान् आसीत्। वज्रायुधसदृशं महास्त्रम् अपि छेत्तुं समर्थम् आसीत् तत् अस्त्रम्। सर्वशक्तियुक्तं तत् महास्त्रं मन्त्रेण अभिमन्त्र्य धनुषि योजितवान् रामः। रावणम् उद्दिश्य प्रयुक्तवान् च। तच्च अस्त्रं रावणस्य वक्षस्थलं विभिद्य तदीयान् प्राणान् अहरत्। रावणस्य शरीरं रथात् अधः अपतत्। तस्य धनुर्बाणादयः हस्तात् च्युताः। एवं रावणस्य इहलोकव्यवहारः समाप्तः। स्वनायकस्य मरणं दृष्ट्वा राक्षसाः हाहाकारं कृतवन्तः। रुदन्तः ते लङ्कानगरं प्रति धावितवन्तः। वानराः शत्रुनायकस्य मरणतः नितरां सन्तुष्टाः आसन्। प्राप्तं जयं स्मरन्तः ते नृत्यं कृतवन्तः। रामम् उन्नीय अटन्तः जयकारं कृतवन्तः।
रामस्य जयः यदा जातः तदा देवदुन्दुभयः ध्वनिं कृतवन्तः। पुष्पवृष्टिः जाता। आकाशे स्थिताः देवाः, गन्धर्वाः, यक्षाः, किन्नराः, किंपुरुषाः, चारणाः च रामस्य प्रशंसां कृतवन्तः। सुग्रीवः अङ्गदः च कृतकृत्यभावेन सन्तोषेण च युक्तौ आस्ताम्। सत्यस्य जयः जातः इत्यतः विभीषणः तृप्तः अस्ति। वानरप्रमुखाः सर्वे सन्तोषेण रामलक्ष्मणयोः स्तुतिं कृतवन्तः। अग्रजस्य मरणं स्मरतः विभीषणस्य खेदः अपि आसीत्। मम अग्रजः महापराक्रमी आसीत्, विद्वान् तपोधनः चापि आसीत्, किन्तु सीतापहरणं कुर्वन् अधर्ममार्गम् आश्रित्य एवं दुर्मरणं प्राप्तवान् इति खेदं प्राप्तवान् विभीषणः। एतज्जानन् रामः विभीषणस्य सान्त्वनं कृतवान्। मित्र विभीषण, रावणः वीरस्वर्गं प्राप्तवान्। वीरोचितं मरणम् एव प्राप्तं तेन। युद्धसमये एव मरणं वीरस्य भूषणम्। मरणं सर्वेषाम् अपि अस्ति एव, किन्तु केचन एव शूराः वीरोचितं मरणं प्राप्नुवन्ति। भवतः अग्रजः भाग्यशाली अस्ति। एषः अभिमानावहः विषयः। शोकं परित्यज्य उत्तरक्रियाविषये इदानीं चिन्तनीयं भवता इति। रामस्य सान्त्वनवचनैः विभीषणस्य खेदः किञ्चिदिव अपगतः। सः रामस्य अनुज्ञां प्राप्य अग्रजस्य उत्तरक्रियार्थं सन्नाहं कर्तुम् उद्युक्तः अभवत्। रावणस्य मरणस्य वार्तां श्रुत्वा तस्य पत्न्यः अन्तःपुरात् निर्गत्य रणरङ्गम् आगतवत्यः। रावणस्य शवस्य उपरि पतित्वा रोदनं कृतवत्यः ताः। पट्टमहिष्याः मन्दोदर्याः दुःखं तु वर्णनातीतम् आसीत्। त्रिषु लोकेषु विजयं प्राप्य देवान् अपि दासान् कृतवतः भवतः एतादृशी गतिः कथं जाता? तत्रापि सामान्यः कश्चन मानवः भवन्तं मारयितुं शक्तवान् इति तु विश्वासानर्हम् इव भाति। प्राणनाथ, एतादृशः क्षणः मया द्रष्टव्यः भवेत् इति कदापि न चिन्तितम् आसीत्। अहो दुर्विधिः, अहो दैवगतिः विचित्रा इति वदन्ती मन्दोदरी उच्चैः आक्रन्दनं कृतवती। तदा रामः विभीषणम् उक्तवान्, विभीषण, कथमपि एतासां सान्त्वनं कृत्वा एताः अन्तःपुरं प्रेषयतु। अग्रजस्य अन्त्यसंस्कारः अविलम्बेन प्रचलतु इति। विभीषणस्य मनसि कश्चन धर्मसन्देहः उत्पन्नः आसीत्। मम अग्रजः रावणः महाज्ञानी, श्रुत्युक्तनित्यकर्मतत्परः च यद्यपि आसीत्, तथापि परवनिताम् अपहरता तेन परमनीचत्वं प्रदर्शितम्। एतादृशस्य अग्रजस्य अन्त्यसंस्कारः किं धर्मसम्मतः स्यात्? एतेन जनाः किं माम् अधर्ममार्गप्रोत्साहकः इति न वदेयुः इति। विभीषणमुखात् एतं सन्देहं ज्ञात्वा उक्तवान् रामः, रावणेन एकः दोषः कृतः स्यात्, तथापि तस्मिन् सद्गुणाः बहवः आसन्, एतत् न विस्मर्तव्यं भवता। वस्तुतः रावणस्य जीवनं प्रशंसनीयम् एव। एतादृशस्य अग्रजस्य अन्त्यसंस्कारकरणं धर्मविरुद्धं कदापि न। निश्चिन्ततया अग्रे गच्छतु भवान् इति। शवदाहार्थं चन्दनकाष्ठैः चिता सज्जीकृता, तदुपरि वस्त्रं प्रसारितम्। ततः रावणस्य शवः तदुपरि शायितः। शास्त्रविध्यनिगुणं संस्कारान् कृत्वा चितायाम् अग्निं योजितवान् विभीषणः। अनन्तरं नद्यां स्नात्वा निवापाञ्जलिः अपि समर्पिता तेन। रावणस्य पत्न्यः लङ्कां प्रति प्रेषिताः।
एवं सर्वाणि कार्याणि समाप्य विभीषणः रामस्य समीपं गतवान्। अनुवर्तते